Please like and subscribe to Nisha's Classics and press the bell icon. Avdhutajnana Sri Guru Deva Sri Pad Sri Vallabha Ansa Deva Sri Dattasman pahideva Deva Deva Bhavagrahya Klesha Harin Sukirta. घोरात्कष्टादुद्धरास्मान्नमस्ते त्वं नो माता त्वं त्राता त्रातायोगक्षें कृत्सद गुरुस्वं तं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात्कष्टादुद्धरास्मान्नमस्ते पापं तापं, तापं व्याधिं मारिं च दैन्यम् भीतिं क्लेशं त्वं हराशुत्वदैन्यं त्रातारन्नो वीक्षईशास्तु जूर्ते भोरात्कष्टादुद्धरास्मान्नमस्ते नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता पूर्वात्रेयानुग्रहं पूर्णराते घोरात्कष्टादुद्धरास्मान्नमस्ते धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते नमस्ते। पञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठे नियतो भक्त्या स श्रीदत्तप्रियो भवेत् इति श्रीमद्वासुदेवानन्दसरस्वती स्वामी विरचितं घोरकष्टोद्धरणस्तोत्रं सम्पूर्णम् चिन्तन श्रीगुरुदेवदत्त श्रीपाद श्रीवल्लभक्तं सदैव श्रीदत्तास्मान् पाहि देवा श्री हिदेवा भावग्राह्यक्लेशहारिन् सुकीर्ते गोरात नमस्ते त्वं नो माता त्वं पितातोधिपस्त्वम् योगक्षें प्रत्सदत् गुरुस्वं तं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात्कष्टादुद्धरास्मान् नमस्ते पापं तापं व्याधिं मादिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदैन्यं त्रातारं नो विक्षैशास्तजूर्ते घोरात्कष्टादुद्धरास्मान्नमस्ते नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता पूर्वात्रेयानुग्रहं पूर्णराते घोरात्कष्टादुद्धरास्मान्नमस्ते धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिम् देहि भुक्तिं च मुक्तिम् भावासक्तिम् चाखिलानन्दमूर्ते घोरात्कष्टादुद्धरास्मान्नमस्ते पञ्चकमेतद्यो लोकमङ्गलवर्धनम् प्रपठेन्यतो नियतो भक्त्या सु श्रीदत्तप्रियो भवेत् इति श्रीमद्वासुदेवानन्दसरस्वतीस्वामी विरचितं घोरकष्ठोद्धरणस्तोत्रं सम्पूर्णम् अवधूतचिन्तनश्रीगुरुदेवरत्त श्रीपादश्रीवल्लभक्तं सदैव श्रीदत्तास्मान् पाहि देवाधिदेवा हिदेवा भावग्राह्यक्लेशहारिन् सुकीर्ते नमस्ते तं नो माता त्वं पितातोधिपस्वं त्रातायोगक्षें प्रत्सदत् गुरुस्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते पापं तापं व्याधिं मादिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदैन्यं त्रातारं नो वीक्षैशास्तु जूर्ते घोरात्कष्टादुद्धरास्मान्नमस्ते नान्यस्त्रातानापि दाता न भर्ता त्तोदेवत्वं शरण्योकहर्ता पूर्वात्रेयानुग्रहं पूर्णराते घोरात्कष्टादुद्धरास्मान्नमस्ते धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोरात्कष्टादुद्धरास्मान्नमस्ते पञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठे नियतो भक्त्या श्रीदत्तप्रियो भवेत् इति सरस्वती स्वामी विरचितम् घोरकष्टोद्धरणस्तोत्रं सम्पूर्णम् अवधूतचिन्तनश्रीगुरुदेवदत्त श्रीपादश्रीवल्लभक्तं सदैव श्रीदत्तास्मान् पाहि देवा हिदेवा भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात्कष्टादुद्धरास्मान्नमस्ते तं नो माता त्वं पितातोधिपस्वं कृत्सद प्रत्सदद्गुरुस्वं तं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात्कष्टादुद्धरास्मान्नमस्ते पापं तापं व्याधिं मादिं च दैन्यम् भीतिं क्लेशं त्वं हराशुत्वदैन्यं त्रातारन्नो वीक्षईशास्तु जूर्ते घोरात्कष्टादुद्धरास्मान्नमस्ते नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता पूर्वात्रेयानुग्रहं पूर्णराते घोरात्कष्टादुद्धरास्मान् नमस्ते धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते नमस्ते पञ्चकमेतद्यो लोकमङ्गलवर्धनम् प्रपठे श्रीदत्तप्रियो भवेत् इति श्रीमद्वासुदेवानन्दसरस्वती स्वामी विरचितं घोरकष्टोद्धरणस्तोत्रं सम्पूर्णम् चिन्तन श्री रत्त श्रीपाद श्रीवल्लभ त्वं सदैव श्रीदत्तास्मान् पाहि देवा हिदेवा भावग्राह्यक्लेशहारिन् सुकीर्ते गोरात नमस्ते त्वं नो माता त्वं पितातोधिपस्त्वम् योगक्षें प्रत्सदत् गुरुस्वं तं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात्कष्टादुद्धरास्मान् नमस्ते पापं तापं व्याधिं मादिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदैन्यं त्रातारं नो वीक्षैशास्तजूर्ते भोरात् नमस्ते नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता पूर्वात्रेयानुग्रहं पूर्णराते भोरात् नमस्ते धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिम् भावासक्तिं चाखिलानन्दमूर्ते घोरात्कष्टादुद्धरास्मान्नमस्ते पञ्चकमेतद्यो लोकमङ्गलवर्धनम् प्रपठे नियतो भक्त्या सु श्रीदत्तप्रियो भवेत् इति स्वामी विरचितं घोरकष्ठोद्धरणस्तोत्रं सम्पूर्णम् अवधूतचिन्तनश्रीगुरुदेवरत् श्रीपाद श्रीवल्लभक्तं सदैव श्रीदत्तास्मान् पाहि देवा हिदेवा भावग्राह्यक्लेशहारिन् सुकीर्ते नमस्ते त्वं नो माता त्वं पिता त्राता त्रातायोगक्षें प्रत्सदत् गुरुस्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते पापं तापं व्याधिं मादिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदैन्यं त्रातारं नो वीक्षैशास्तु जूर्ते घोरात्कष्टादुद्धरास्मान्नमस्ते नान्यस्त्रातानापि दाता न भर्ता त्तोदेवत्वं शरण्योकहर्ता पूर्वात्रेयानुग्रहं पूर्णराते घोरात्कष्टादुद्धरास्मान्नमस्ते धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोरात्कष्टादुद्धरास्मान्नमस्ते पञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठे नियतो भक्त्या श्रीदत्तप्रियो भवेत् इति सरस्वती स्वामी विरचितम् भोरकष्ठोद्धरणस्तोत्रं सम्पूर्णम् अवधूतचिन्तनश्रीगुरुदेवदत्त श्रीपाद श्रीवल्लभक्तं सदैव श्रीदत्तास्मान् पाहि देवा हिदेवा भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात्कष्टादुद्धरास्मान्नमस्ते त्वं नो माता त्वं पितातोऽधिपस्वं त्रातायोगक्षें कृत्सद गुरुस्वं तं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात्कष्टादुद्धरास्मान्नमस्ते पापं तापं व्याधिं मादिं च दैन्यम् भीतिं क्लेशं त्वं हराशुत्वदैन्यं त्रातारं नो वीक्षैशास्तु जूर्ते घोरात्कष्टादुद्धरास्मान्नमस्ते नमस्ते दाता न भर्ता त्वत्तो देवत्वं कहर्ता पूर्वात्रेयानुग्रहं पूर्णराते घोराकष्टादुद्धरास्मान्नमस्ते धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोरात्कष्टादुद्धरास्मान्नमस्ते पञ्चकमेतद्यो लोकमङ्गलवर्धनम् प्रपठे नियतो भक्त्या भवेत् इति श्रीमद्वासुदेवानन्दसरस्वती स्वामी विरचितं घोरकष्टोद्धरणस्तोत्रं सम्पूर्णम् अवधूतचिन्तनश्रीगुरु देवदत्त श्रीपाद श्रीवल्लभक्तं सदैव श्रीदत्तास्मान् पाहि देवा हिदेवा भावग्राह्यक्लेशहारिन् सुकीर्ते गोरात नमस्ते त्वं नो माता त्वं पितातोऽधिपस्त्वम् योगक्षें कृत्सद गुरुस्वं तं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरास्मान् नमस्ते पापं तापं व्याधिं मादिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदैन्यं त्रातारं नो वीक्षईशास्तचूर्ते घोरात्कष्टादुद्धरास्मान्नमस्ते नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता पूर्वात्रेयानुग्रहं पूर्णराते घोरात्कष्टादुद्धरास्मान्नमस्ते धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिम् चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते पञ्चकमेतद्यो लोकमङ्गलवर्धनम् प्रपठे नियतो भक्त्या श्रीदत्तप्रियो भवेत् इति श्रीमद्वासुदेवानन्दसरस्वती स्वामी विरचितं भोरकष्ठोद्धरणस्तोत्रं सम्पूर्णम् अवधूतचिन्तनश्रीगुरुदेवरत् श्रीपाद श्रीवल्लभक्तं सदैव श्रीदत्तास्मान् पाहि देवाहिदेवा भावग्राह्यक्लेशहारिन् सुकीर्ते नमस्ते त्वं नो माता त्वं पिता पितातोधिपस्त्वं त्रातायोगक्षें प्रत्सदत् गुरुस्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात्कष्टादुद्धरास्मान्नमस्ते पापं तापं व्याधिं मादिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदैन्यं त्रातारं नो वीक्षैशास्तजूर्ते घोरात्कष्टादुद्धरास्मान्नमस्ते नान्यस्त्राता नापि दाता न भर्ता तत्तो देवत्वं शरण्योकहर्ता पूर्वात्रेयानुग्रहं पूर्णराते भोराकष्टादुद्धरास्मान्नमस्ते धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोरात्कष्टादुद्धरास्मान्नमस्ते पञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठे नियतो भक्त्या श्रीदत्तप्रियो भवेत् इति श्री सरस्वती स्वामी विरचितम् ष्ठोद्धरणस्तोत्रं सम्पूर्णम् अवधूतचिन्तनश्रीगुरुदेवदत्त श्रीपाद श्रीवल्लभक्तं सदैव श्रीदत्तास्मान् पाहि देवा हिदेवा भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात्कष्टादुद्धरास्मान्नमस्ते त्वं नो माता त्वं पिता त्राता त्रातायोगक्षें कृत्सद गुरुस्वं तं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात्कष्टादुद्धरास्मान्नमस्ते पापं तापं व्याधिं मादिं च दैन्यम् भीतिं क्लेशं त्वं हराशुत्वदैन्यं त्रातारं नो वीक्षैशास्तु जूर्ते घोरात्कष्टादुद्धरास्मान्नमस्ते नान्यस्त्रातानापि दाता न भर्ता त्वत्तो देवत्वं शरण्यो कहर्ता पूर्वात्रेयानुग्रहं पूर्णराते नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते नमस्ते। पञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठे नियतो श्रीदत्तप्रियो भवेत् इति श्रीमद्वासुदेवानन्दसरस्वती स्वामी विरचितं घोरकष्टोद्धरणस्तोत्रं सम्पूर्णम् अवधूतचिन् श्रीगुरुदेवदत्त श्रीपाद श्रीवल्लभत्वं सदैव श्रीदत्तास्मान् पाहि देवा श्री हिदेवा भावग्राह्यक्लेशहारिन् सुकीर्ते नमस्ते त्वं नो माता त्वं पितातोधिपस्त्वम् योगक्षें कृत्सद गुरुस्वं तं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात्कष्टादुद्धरास्मान् नमस्ते पापं तापं व्याधिं मादिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदैन्यं त्रातारं नो वीक्षैशास्तजूर्ते भोरात्कष्टादुद्धरास्मान्नमस्ते नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्यो कहर्ता पूर्वात्रेयानुग्रहं पूर्णराते भोरात् कष्टादुद्धरास्मान्नमस्ते धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोरात् नमस्ते। पञ्चकमेतद्यो लोकमङ्गलवर्दनम् प्रपठे नियतो भक्त्या सु श्रीदत्तप्रियो भवेत् इति श्रीमद्वासुदेवानन्दसरस्वती स्वामी विरचितं घोरकष्टोद्धरणस्तोत्रं सम्पूर्णम्